यद्दारु ब्रह्ममूर्तिः प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्षं भवजलतरणिः सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनिमित्तं श्रीपतिर्वैष्णवानां शैवानां भैरवाख्यं पशुपतिरिति जासाक्ततत्त्वो च शक्तिः बौद्धानां बुद्धरूपं ऋषभजति वरं जैनसिद्धान्तसारं सादेवं पातु नित्यं कलिकुलगुहरं श्रीनीलशैलाधिनाथम्।